Sixth shloka. न शुक्लं न शुक्लं न कृष्णं न कृष्णं न रक्तं न रक्तं न पीतं न पीतं न कुब्जं न कुब्जं न पीनं न पीनं न ह्रस्वं न ह्रस्वं न दीर्घं न दीर्घम् अरूपं तथा अरूपं तथा ज्योतिराकारकत्वात् ज्योतिराकारकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम्। With you. न शुक्लं न कृष्णं न रक्तं न पीतं न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् अरूपं तथा ज्योतिराकारकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम्। Full shloka. न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् तदेकोऽवशिष्टः शिवः केवलोऽहम् तदेकोऽवशिष्टः शिवः केवलोऽहम्।